श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। सोऽर्थस्तद्व्यक्तिसामर्थ्ययोगी इत्यादेः श्लोकस्य वृत्तिपाठे शब्दार्थशासनज्ञानम् इत्येनं विषयम् इदानीं पश्यामः। केवलेन शब्दार्थशासनज्ञानेन काव्येषु आत्मभूतः प्रतीयमानः न वेद्यते इति अस्माभिः पूर्वं ज्ञातम्। तर्हि शब्दार्थशासनज्ञानम् इत्येतत् किम् इति किञ्चित् पश्यामः। काव्येषु प्रयुज्यमानस्य अर्थस्य द्वौ भेदौ स्तः, वाच्यः प्रतीयमानश्च। वाच्यप्रतीयमानाख्यौ तस्य भेदा उभौ स्मृतौ इति पूर्वमुक्तम्। अनेन कारिकाभागेन आचार्यः प्रारम्भे इदमेव प्राकटयत्। अनयोः उभयोः अर्थयोः मध्ये वाच्यार्थः नितरां प्रसिद्धः भवति। शब्दात् साक्षात् संकेतितस्य अर्थस्य बोधः जायते। अयं च संकेतितः अर्थः वाच्यार्थः इति उच्यते। वाच्यस्यार्थस्य ज्ञानं कोशादिभ्यः जायते। वाच्यार्थस्य बोधकः शब्दः कथं भवति इति व्याकरणात् ज्ञायते। प्रकृति प्रत्ययादि विवेचनेन शब्दानां ज्ञानं जायते। शब्दः शुद्धश्चेदेव तस्मात् शब्दात् अर्थस्य बोधः भवति, नो चेत् न भवति। व्याकरणज्ञानेनैव साधुशब्दानाम् अवगमने प्रयोगे च सामर्थ्यम् अधिगच्छति कश्चन। सुप्रयुक्तेभ्यः सुशब्देभ्यः अर्थः अवगम्यते। अतः अर्थस्य ज्ञाने शब्दशास्त्रस्य व्याकरणस्य अर्थप्रतिपादकशास्त्रस्य कोशादेश्च ज्ञानम् अत्यन्तम् अपेक्षितं भवति। इदमेव उक्तं कारिकायां शब्दार्थशासनज्ञानम् इति। शब्दश्च अर्थश्च शब्दार्थौ। शब्दार्थयोः शासनं शब्दार्थशासनं। शासनं नाम शास्त्रम्। एवं शब्दशासनस्य अर्थशासनस्य च ज्ञानं शब्दार्थशासनज्ञानम् इति उच्यते। शब्दशासनं व्याकरणम्। भगवान् पतञ्जलिः व्याकरणमहाभाष्ये अथ शब्दानुशासनम् इत्येव खलु वदति। अर्थप्रतिपादकं शास्त्रं कोशादिः भवति। कोशेन पदानां संकेतितार्थबोधो जायते। अस्य अर्थस्य अवबोधकः अयं शब्दः वाचकः इति उच्यते। अस्य शब्दस्य अयमर्थः वाच्यः। एवञ्च शब्दार्थशासनज्ञानेन वाच्यवाचकसम्बन्धपरिज्ञानं वाच्यार्थावगतिश्च जायते। काव्यार्थः प्रतीयमानार्थः स च वाच्यादर्थात् सुदूरं भेदवान् इति अस्माभिः पूर्वमेव पठितमस्ति। शब्दार्थशासनज्ञानेन वाच्यार्थस्यैव अवगतिर्जायते, न तु प्रतीयमानार्थस्यापि। तर्हि प्रतीयमानश्च अर्थः कैः ज्ञायते? काव्यार्थतत्त्वज्ञैरेव ज्ञायते। तर्हि काव्यार्थतत्त्वज्ञाः इत्यनेन किम् अभिप्रेतम्? वाच्यार्थः प्रतीयमानार्थ इति काव्ये अर्थः द्विविधः भवति इति एतत्तु सिद्धमेव।
तत्र प्रतीयमानार्थः काव्ये प्रधानभूतः इत्यपि अस्माभिः ज्ञातम्। स च प्रतीयमानः वस्तुमात्रम् अलङ्काराः रसादयश्चेति त्रिविधः भवति। एतेषु त्रिविधेषु अपि प्रतीयमानेषु नाम प्रतीयमानार्थेषु रसादिरूपः तृतीय एव काव्यार्थः इति निश्चयेन वक्तुं शक्यते। आनन्दवर्धनाचार्येणापि स्पष्टतया उक्तमस्ति, काव्यस्यात्मा स एवार्थः तथा चादिकवेः पुरा इत्यादि कारिकायाम्। एतस्या एव कारिकायाः व्याख्यानावसरे लोचनकारः अभिनवगुप्तोऽपि वदति, वस्तुतः रस एव आत्मा, वस्त्वलङ्कारध्वनिः तु तं प्रति पर्यवस्येते इति। आस्वादनात्मानुभवः रसः काव्यार्थ इति उच्यते इत्यपि प्रसिद्धं वचनमेव अस्ति। अतः काव्यार्थः रसः। काव्यार्थरूपं तत्त्वं काव्यार्थतत्त्वं रसतत्त्वम् इति निष्कर्षः। ये काव्यार्थतत्त्वं जानन्ति ते काव्यार्थतत्त्वज्ञाः। काव्यात्मभूतः प्रतीयमानार्थः काव्यार्थतत्त्वज्ञैरेव वेद्यः भवति। काव्यार्थतत्त्वज्ञाः सहृदयाः भवन्ति। काव्यार्थः रसः। अतः काव्यार्थतत्त्वज्ञाः रसज्ञाः। रसज्ञतैव सहृदयत्वम् इति तृतीयोद्योते आनन्दवर्धनेन कथितमस्ति। रसज्ञता एव सहृदयत्वम् इति। एवम् अस्माभिः शब्दार्थशासनज्ञानं काव्यार्थतत्त्वज्ञाः इत्यनयोः शब्दयोः अर्थः ज्ञातः। इदानीं तौ शब्दार्थौ महाकवेः इति अस्ति खलु। तत्र महाकवेः शब्दार्थचयनं कथं भवति इत्येतदिदानीं पश्यामः। शब्दार्थशरीरं तावत् काव्यम् इति अस्मिन्नेव ग्रन्थे इत्युक्ते आनन्दवर्धनस्य ध्वन्यालोके अस्माभिः पठितं। काव्ये प्रयुज्यमानौ शब्दार्थौ लोकव्यवहारे प्रयुक्ताभ्यां शब्दार्थाभ्यां नितरां भिन्नौ स्तः। लोके प्रयुक्तेभ्यः शब्देभ्यः प्रायः वाच्यार्थस्यैव बोधः जायेत, परन्तु महाकवीनां वाणीषु वाच्यादन्यः प्रतीयमान इति कश्चन अपूर्वः अर्थः अङ्गनासु लावण्यमिव विलसति। लावण्येन विना यथा दोषरहितमपि ललनामुखं सुन्दरं न प्रतीयते, तथैव प्रतीयमानेन विना काव्यमपि न प्रतीयते, न शोभते। अतएव शब्दार्थयोः चयने कविना अत्यन्तम् अवहितेन भाव्यम्। प्रतीयमानार्थप्रतिपादने नितरां समर्थौ शब्दार्थौ एव काव्यस्य विषयौ, न तु वाच्यार्थमात्रप्रतिपादने समर्थौ। व्यवहारेपि शब्दार्थयोः साहित्यमस्ति, तथापि काव्ये शब्दार्थयोः यत् साहित्यं तदपूर्वमेव भवति इति वक्रोक्तिजीविते कुन्तकाचार्योऽपि स्वीकरोति। काव्ये विद्यमानयोः शब्दार्थयोः साहित्यं कथं भवति इत्यपि वक्रोक्तिजीविते तेन कथितमस्ति। शब्दो विवक्षितार्थैकवाचकोऽन्येषु सत्स्वपि अर्थः सहृदयाह्लादकारी स्वस्पन्दसुन्दरः। प्रथमोन्मेषे नवमा कारिका इयम्। तदेव
आनन्दवर्धनाचार्येणापि एवमुक्तं। सोऽर्थस्तद्व्यक्तिसामर्थ्ययोगी शब्दश्च कश्चन यत्नतः प्रत्यभिज्ञेयौ तौ शब्दार्थौ महाकवेः इति। वस्तुतः उभयोरपि कारिकयोः अभिप्रायः समानः एव। शब्दविशेषात् व्यञ्जनाव्यापारजन्यप्रतीतिविषयत्वेन अनुभूतः अर्थः तादृशस्यार्थस्य अभिव्यक्तौ समर्थः शब्दविशेषः अपूर्वः वर्तते। अर्थोऽपि अपूर्वः, शब्दविशेषोऽपि अपूर्वः। अहं महाकविः भूयासम् इति यः आशास्ते तस्य इमौ शब्दार्थौ, कौ शब्दार्थौ? व्यञ्जनाव्यापारजन्यप्रतीतिविषयत्वेन अनुभूतः अर्थः तादृशार्थस्य अभिव्यक्तौ समर्थः शब्दविशेषः। इमौ शब्दार्थौ प्रयत्नेन प्रत्यभिज्ञेयौ। अत्र आनन्दवर्धनाचार्यस्य प्रत्यभिज्ञेयौ इति शब्दः अत्यन्तम् अवधेयः। अभिनवगुप्तः लोचने शब्दस्यास्य विशिष्टं व्याख्यानं कुरुते। प्रत्यभिज्ञेयौ इति अर्हार्थे कृत्यप्रत्ययः विहितः। सर्वोऽपि हि तयोः प्रत्यभिज्ञाने यतते। लोकसिद्धत्वम् अत्र प्रमाणम्। काव्यं तु जातु जायेत कस्यचित् प्रतिभावतः इति प्रसिद्धं कथनमस्ति। कवेः मनसि स्वयमेव एतत् शब्दार्थयुगलं परिस्फुरति। स्वयं परिस्फुरतोपि शब्दार्थयुगलस्य इदमित्थम् इति विशेषतो निरूपणेन तत् प्रत्यभिज्ञातं भवति। तेन ज्ञातस्यापि विशेषतः अनुसन्धानात्मकं निरूपणं प्रत्यभिज्ञानमुच्यते। कवेः सहृदयस्यापि निरन्तरं शब्दार्थयोः अनुशीलनम् अपेक्षितं भवति। यतोहि लोकप्रसिद्धेभ्यः शब्दार्थयुगलेभ्यः काव्यगतं शब्दार्थयुगलम् अत्यन्तं भिन्नं भवति। शिवलीलार्णवे एवमुक्तं, यानेव शब्दान् वयमालपामः यानेव चार्थान् वयमुल्लिखामः तैरेव विन्यासविशेषभव्यैः सम्मोहयन्ते जगतः कवीन्द्राः। इत्युक्ते वयं यान् शब्दान् वदेम, यान् च अर्थान् उद्दिश्य वदेम, एतत् सर्वं लोकेऽपि भवति, काव्येऽपि तदेव भवति। परन्तु काव्ये विशेषः कः? विन्यासविशेषभव्यैः, भव्यतया विशिष्टतया विन्यासं कृत्वा कवीन्द्राः तैरेव शब्दैः तैरेव अर्थैः समस्तं जगत् सम्मोहयन्ते। एवं साहित्ये शब्दार्थचयनस्य महत् प्राधान्यमस्ति। तस्य वैशिष्ट्येनैव महाकविपदप्राप्तिरपि जायते इत्येतत् अस्याः कारिकायाः तात्पर्यं वर्तते।